अथ षष्ठः सर्गः। गते पुरोहिते रामः स्नातो नियतमानसः सह पत्न्या विशालाक्ष्या नारायणमुपागमत्। प्रगृह्य शिरसा पात्रीम् हविषो विधिवत्ततः महते दैवतायाज्यम् जुहावज्ज्वलितानले। शेषम् च हविषस्तस्य प्राश्याशास्यात्मनः प्रियम् ध्यायन्नारायणम् देवम् स्वास्तीर्णे कुशसंस्तरे। वाग्यतः सह वैदेह्या भूत्वा नियतमानसः श्रीमत्यायतने विष्णोः शिष्ये नरवरात्मजः। एकयामावशिष्टायाम् रात्र्याम् प्रतिविबुध्य सः अलङ्कारविधिम् सम्यक् कारयामास वेश्मनः। तत्र शृण्वन् सुखावाचः सूतमागधवन्दिना पूर्वाम् सन्ध्यामुपासीनो जजापसु समाहितः। तुष्टावप्रणतश्चैव शिरसा मधुसूदनम् विमलक्षौमसंवीतो वाचयामास सद्विजान्। तेषाम् पुण्याः घोषोऽथ गम्भीरमधुरस्तथा अयोध्याम् पूरयामास तूर्यघोषानुनादितः। कृतोपवासम् तु तदा वैदेह्या सह राघवम् अयोध्यानिलयः श्रुत्वा सर्वः प्रमुदितो जनः। ततः पौरजनः सर्वः श्रुत्वा रामाभिषेचनम् प्रभाताम् रजनीम् दृष्ट्वा चक्रे शोभयितुम् पुरीम्। सिताभ्रशिखराभेषु देवतायतनेषु च चतुष्पथेषु रथ्यासु चैत्येष्वट्टालकेषु च नानापण्यसमृद्धेषु वणिजामापणेषु च कुटुम्बिनाम् समृद्धेषु श्रीमत्सु भवनेषु च सभासु चैव सर्वासु वृक्षेष्वालक्षितेषु च ध्वजाः समुच्छ्रिताः साधुपताकाश्चाभवंस्तथा नटनर्तकसङ्घानाम् गायकानाम् च गायताम् मनःकर्णसुखावाचः शुश्रावजनता ततः। रामाभिषेकयुक्ताश्च कथाश्चक्रुर्मिथो जनाः रामाभिषेके सम्प्राप्ते चत्वरेषु गृहेषु च बाला अपि क्रीडमाना गृहद्वारेषु सङ्घषः। रामाभिषवसंयुक्ताश्चक्रुरेव कथामिथः कृतपुष्पोपहारश्च धूपगन्धाधिवासितः। राजमार्गः कृतः श्रीमान् पौरैरामाभिषेचने प्रकाशकरणार्थम् च निशागमनशङ्कया दीपवृक्षांस्तथा चक्रुरनुरथ्यासु सर्वशः। अलङ्कारम् पुरस्यैवम् कृत्वा तत्पुरवासिनः आकाङ्क्षमाणा रामस्य यौवराज्याभिषेचनम् समेत्य सङ्घषः सर्वे चत्वरेषु सभासु च कथयन्तोऽमितस्तत्र प्रशशंसुर्जनाधिपम्। अहो महात्मा राजायमिक्ष्वाकुकुलनन्दनः ज्ञात्वा वृद्धम् स्वमात्मानम् रामम् राज्येऽभिषेक्ष्यति। सर्वे ह्यनुगृहीता स्म यन्नो रामो महीपतिः चिराय भविता गोप्ता दृष्टलोकपरावरः। अनुद्धतमना विद्वान् धर्मात्मा भ्रातृवत्सलः यथा च भ्रातृषु स्निग्धस्तथास्मास्वपि राघवः। चिरम् जीवतु धर्मात्मा राजा दशरथो नघः यत्प्रसादेनाभिषिक्तम् रामम् द्रक्ष्यामहे वयम्। एवम् विधम् कथयताम् पौराणाम् शुश्रुवुः परे दिग्भ्यो विश्रुतवृत्तान्ताः प्राप्ता जानपदा जनाः। ते तु दिग्भ्यः पुरीम् प्राप्ता द्रष्टुम् रामाभिषेचनम्। रामस्य पूरयामासुः पुरीम् जानपदा जनाः जनौघैस्तैर्विसर्पद्भिः शुश्रुवे तत्प्रणिस्वनः। पर्वसूदीर्णवेगस्य सागरस्येव निस्वनः। ततस्तदिन्द्रक्षयसन्निभम् पुरम् दिदृक्षुभिर्जानपदैरुपाहितैः समन्ततः सस्वनमाकुलम् बभौ समुद्रयादोभिरिवार्णवोदकम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे षष्ठः सर्गः। अथ सप्तमः सर्गः।
ज्ञातिदासीयतो जाता कैकेय्या तु सहोषिता प्रासादम् चन्द्रसङ्काशमारुरोहयदृच्छया सिक्तराजपथाम् कृत्स्नाम् प्रकीर्णकमलोत्पलाम् अयोध्याम् मन्थरा तस्मात् प्रासादादन्ववैक्षत पताकाभिर्वरार्हाभिर्ध्वजैश्च समलङ्कृताम् सिक्ताम् चन्दनतोयैश्च शिरस्नातजनैर्युताम् माल्यमोदकहस्तैश्च द्विजेन्द्रैरभिनादिताम् शुक्लदेवगृहद्वाराम् सर्ववादित्रनादिताम् सम्प्रहृष्टजनाकीर्णाम् ब्रह्मघोषनिनादिताम् प्रहृष्टवरहस्त्यश्वाम् सम्प्रनर्दितगोवृषाम् हृष्टप्रमुदितैः पौरैरुच्छ्रितध्वजमालिनीम् अयोध्याम् मन्थरा दृष्ट्वा परम् विस्मयमागता सा हर्षोत्फुल्लनयनाम् पाण्डुरक्षौमवासिनीम् अविदूरे स्थिताम् दृष्ट्वा धात्रीम् पप्रच्छ मन्थरा उत्तमेनाभिसंयुक्ता हर्षेणार्थपरा सती राममाता धनम् किन्नु जनेभ्यः सम्प्रयच्छति अतिमात्रम् प्रहर्षः किम् जनस्यास्य च शंसमे कारयिष्यति किम् वापि सम्प्रहृष्टो महीपतिः विदीर्यमाणा हर्षेण धात्री तु परया मुदा आचचक्षेथ कुब्जायै भूयसीम् राघवे श्रियम् श्वः पुष्येण जितक्रोधम् यौवराज्येन चानघम् राजा दशरथो राममभिषेक्ता हि राघवम् धात्र्यास्तु वचनम् श्रुत्वा कुब्जा क्षिप्रममर्षिता कैलासशिखराकारात् प्रासादादवरोहता सा दह्यमाना क्रोधेन मन्थरा पापदर्शिनी शयानामेव कैकेयीमिदम् वचनमब्रवीत् उत्तिष्ठ मूढे किम् शेषे भयम् त्वामभिवर्तते उपप्लुतमघौघेन नात्मानमवबुध्यसे अनिष्टे सुभगाकारे सौभाग्येन विकत्थसे चलम् हि तव सौभाग्यम् नद्याः स्रोत इवोष्णगे एवमुक्ता तु कैकेयी रुष्टया परुषम् वचः कुब्जया पापदर्शिन्या विषादमगमत्परम् कैकेयी त्वब्रवीत् कुब्जाम् कच्चित् क्षेमम् न मन्थरे विषण्णवदनाम् हि त्वाम् लक्षये भृशदुःखिताम् मन्थरा तु वचः श्रुत्वा कैकेय्या मधुराक्षरम् उवाच क्रोधसंयुक्ता वाक्यम् वाक्यविशारदा सा विषण्णतरा भूत्वा कुब्जा तस्याम् हितैषिणी विषादयन्ती प्रोवाच भेदयन्ती च राघवम् अक्षयम् सुमहद्देवि प्रवृत्तम् त्वद्विनाशनम् रामम् दशरथो राजा यौवराज्येऽभिषेक्ष्यति सास्म्यगाधे भये मग्ना दुःखशोकसमन्विता दह्यमानानलेनेव त्वद्धितार्थमिहागता तव दुःखेन कैकेयी मम दुःखम् महद्भवेत् त्वद्वृद्धौ मम वृद्धिश्च भवेदिह न संशयः नराधिपकुले जाता महिषी त्वम् महीपतेः उग्रत्वम् राजधर्माणाम् कथम् देवि न बुध्यसे धर्मवादी शठो भर्ता श्लक्ष्णवादी च दारुणः शुद्धभावेन जानीषे तेनैव मतिसन्धिता उपस्थितः प्रयुञ्जानस्त्वयि सान्त्वमनर्थकम् अर्थेनैवाद्यते भर्ता कौसल्याम् योजयिष्यति अपवाह्यतु दुष्टात्मा भरतम् तव बन्धुषु काल्ये स्थापयिता रामम् राज्ये निहतकण्टके शत्रुः पतिप्रवादेन मात्रे वहितकाम्य